आम्। अस्तु, मङ्गलश्लोकेन आरम्भं करोमि। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। अस्तु, वयं एकोनषष्टितमं श्लोकं पठितवन्तः खलु गतकक्षायाम्। अस्तु महोदय। एतावत्पर्यन्तम् इदानीं यः सन्तुष्टः तस्यापि धनं नापेक्षितं, यः न सन्तुष्टः तस्यापि धनं नापेक्षितम् इति। तत्र पूर्वं यदि कस्यचित् दुःखमस्ति अथवा समस्याः सन्ति तर्हि धनेन किमपि प्रयोजनं नास्ति इत्युक्तम्। अन्ते यः विरक्तः भवति अथवा यः सन्तुष्टः भवति तस्यापि धनेन विशेषप्रयोजनं किमपि नास्ति इति अन्ते उच्यते। समानेषु व्यतीतेषु स्वजने शून्यचेतसः विरसासारसंसार विरक्तस्य धनेन किम् इत्युक्ते कश्चित् विरक्तः चेत् तस्यापि धनेन किमपि प्रयोजनं नास्ति। तथैव अग्रे यथावाप्तोपयुक्तार्थनिश्चिन्तस्य विपश्चितः अत्यल्पपरितुष्टस्य सन्तुष्टस्य धनेन किम्। कश्चित् सन्तुष्टः अस्ति, तृप्तः अस्ति, तस्यापि धनेन किमपि प्रयोजनं नास्ति इति अत्र वदति। अग्रे बालस्तृणे च कनके च समानदृष्टिः इष्टं न वेत्ति विषयेष्वविशेषबुद्धिः वित्तेन कोशपरिपोषसहेन तस्मिन् काले विवेकविकलो वद किं करोति। छन्दः अत्र परिवर्तितम्। वसन्ततिलक इति एतस्य वृत्तस्य नाम। बालस्तृणे च कनके च समानदृष्टिः इष्टं न वेत्ति विषयेष्वविशेषबुद्धिः वित्तेन कोशपरिपोषसहेन तस्मिन् काले विवेकविकलो वद किं करोति। कश्चित् बालः तृणे च कनके च समानदृष्टिः, तृणं वा भवतु कनकम् इत्युक्ते सुवर्णं वा भवतु, तत्र तस्य दृष्टिः समाना भवति। इष्टं न वेत्ति विषयेष्वविशेषबुद्धिः, सः अविशेषबुद्धिः। अविशेषबुद्धिः इत्युक्ते तस्य बुद्धिः विशेषं न गृह्णाति इति। विशेषं न गृह्णाति इत्युक्ते इदानीं तृणम् अस्ति, तस्य पुरतः कनकम् अस्ति, तस्य दृष्ट्या तद्वयमपि समानमेव। कनकात् कः विशेषः कनके अस्ति, तृणात् विशेषः कनके कः अस्ति इति सः न जानाति। विशेषः इत्युक्ते विशेषः कश्चन अंशः इत्युक्ते विशेषं महत्त्वं कनके किमस्ति तृणापेक्षया इति सः न जानाति। अतः तत्र अविशेषबुद्धिः इति पदम्। अत्र एतादृशानि बहूनि पदानि अत्र प्राप्यन्ते एतेषु काव्येषु। इदानीम् एतादृशानां शब्दानां प्रयोगं वयमपि कर्तुं शक्नुमः। अविशेषबुद्धिः, कश्चित् अविशेषबुद्धिः इत्युक्ते तस्य बुद्धिः एतत् उत्तमम्, एतत् असमीचीनम्, एतत् समीचीनम्, एतत् श्रेष्ठम्, एतत् निकृष्टम् इत्येवं तस्य पृथक्करणबुद्धिः नास्ति। अथवा एतत् अधिकमूल्यम्, एतत् अल्पमूल्यम्। अधिकमूल्यम् इत्युक्ते अधिकमूल्यं वस्तु इति। एवमेव एतत् अल्पमूल्यं वस्तु इत्येवं रीत्या तस्य बुद्धिभेदः नास्ति इति। बुद्धिभेदः इत्युक्ते तत्र विशेषबुद्धिः तस्य नास्ति इति। सर्वं समानतया पश्यति, एकम् अधिकम् एकं न्यूनम् इति न पश्यति। तादृशी बुद्धिः यस्य अस्ति सः विशेषबुद्धिः इत्युक्ते
यः एतत् अधिकम् एतत् न्यूनम् इति पश्यति सः विशेषबुद्धिः। यः तथा न पश्यति सर्वं समानतया पश्यति सः अविशेषबुद्धिः। अत्र विशेषबुद्धिः इत्युक्ते यस्य बुद्धिः विशेषा भवति सः विशेषबुद्धिः, यस्य बुद्धिः अविशेषा भवति सः अविशेषबुद्धिः। अतः एतद्द्वयमपि विशेषबुद्धिः इति वा भवतु अविशेषबुद्धिः इति वा भवतु तस्य मनुष्यस्य विशेषणम्। एवञ्च सः इष्टं न वेत्ति विषयेषु, विषयेषु इष्टं न वेत्ति इत्युक्ते विषयेषु इत्युक्ते वस्तुषु एतत् मम इष्टम् एतत् अनिष्टम्, इष्टम् अनिष्टम् इति सः भिन्नरीत्या चिन्तयेत्, किन्तु तस्य उपयोगदृष्ट्या अथवा तस्य मूल्यदृष्ट्या सः न चिन्तयति। अतः वित्तेन कोशपरिपोषसहेन तस्मिन् काले विवेकविकलो वद किं करोति। विवेकविकलः सः, विवेकः इति शब्दस्य पुनः स एव अर्थः। इदानीम् अविशेषबुद्धिः इति यदुक्तं तस्य विरुद्धं विवेकः इत्युक्ते विशेषबुद्धिः इत्यर्थः। विवेकः इत्युक्ते एतत् अधिकम् एतत् अल्पम् इत्येवं रीत्या पृथक् कर्तुं समर्था बुद्धिः एव विवेकः इत्युच्यते। तादृशेन विवेकेन सः विकलः। अत्र विवेकः इत्युक्ते किं समीचीनं किं न समीचीनम् इति तादृशं चिन्तनम् इति तात्पर्येण न, अपि तु प्रयोजनदृष्ट्या एतस्य प्रयोजनम् अधिकम् एतस्य प्रयोजनं न्यूनम् अथवा एतत् अधिकं मूल्यम् एतत् अल्पमूल्यम् इत्येतादृशी बुद्धिः इत्युक्ते एषा बुद्धिः एव पृथक्करणबुद्धिः। तादृशी पृथक्करणबुद्धिः एव विवेकः इत्युच्यते। तादृशः विवेकः तस्य बालस्य, इदानीं बालस्य विषये उच्यते, तस्य बालस्य तादृशी बुद्धिः नास्ति इति कारणेन सः विवेकविकलः इत्युक्ते विवेकहीनः। सः धने किं करोति, कीदृशं धनं, वित्तेन कोशपरिपोषसहेन। किमर्थम् इत्युक्ते वित्तं कीदृशं, कोशपरिपोषसहः। कोशपरिपोषसहः इत्युक्ते कोशं वर्धयति, कोशं परिपुष्णाति। कोशः इत्युक्ते ट्रेजर् इति, तस्य वर्धनं करोति, तस्य वृद्धिं करोति वित्तं। तादृशे वित्ते विवेकविकलः बालः किं करोति इत्युक्ते तस्यापि धनेन किमपि प्रयोजनं नास्ति इति। अत्र वद किं करोति इत्येवम् अग्रे केषुचित् श्लोकेषु अन्ते तदेव भवति। अतः बालः तृणे च कनके च समानदृष्टिः इष्टं न वेत्ति विषयेष्वविशेषबुद्धिः वित्तेन कोशपरिपोषसहेन तस्मिन् काले विवेकविकलो वद किं करोति। अनन्तरं प्राणाधिकस्य सुहृदः तरुणीजनस्य पुत्रस्य वा गुणनिधेः सहसा वियोगे शोकेन शोचति यदा विवशः शरीरी रत्नाचलैरपि तदा वद किं करोति। कश्चित् धनिकः अस्ति, सः तस्य प्राणाधिकस्य सुहृदः वियोगः जातः। वियोगः इत्युक्ते तत्र मरणम् इति तात्पर्यम्। तदा सः किं करोति, पुनः तरुणीजनस्य, तरुणीजनः इत्युक्ते अत्र तस्य पत्नी इति स्वीकर्तुं शक्यते, तस्याः वियोगः जायते। तदा सः किं करोति, पुत्रस्य वा गुणनिधेः, गुणनिधिः कश्चन पुत्रः, गुणानां निधिः कश्चित् पुत्रः अस्ति, तस्य वियोगः जातः। तदा सः किं करोति, शोकेन शोचति यदा विवशः शरीरी, तदा सः शरीरी, शरीरी इत्युक्ते जीवः इत्यर्थः, जीवी इत्यर्थः। अत्र तु सः मनुष्यः शोकेन शोचति, दुःखेन शोचति, दुःखेन सः पीडितः भवति। विवशः, विवशः इत्युक्ते तस्य नियन्त्रणरहितः इत्यर्थः। इत्युक्ते स्वस्य नियन्त्रणं कर्तुम् अशक्नुवन्, स्वस्य निग्रहं कर्तुम् अशक्नुवन् सः शोचति, शोकम् अनुभवति। तदा रत्नाचलैरपि तदा वद किं करोति। रत्नाचलैः, रत्नानाम् अचलः अस्ति चेदपि, अचलः इत्युक्ते पर्वतः,
रत्नानाम् अचलः अस्ति चेदपि सः किं कर्तुं शक्नोति? किमपि कर्तुं न शक्नोति। एवञ्च प्राणाधिकस्य सुहृदः तरुणीजनस्य पुत्रस्य वा गुणनिधेः सहसा वियोगे। सहसा इत्युक्ते झटिति अनिरीक्षिततया, तत्र पूर्वनिरीक्षा एव न कृता तेन, निरीक्षां विना तेषां वियोगः जातः। तदा सः किं कर्तुं शक्नोति, किं करोति? अनन्तरं नार्थं शृणोति न पुनः स्थितिमीहते वा, स्पर्शं न वेत्ति नरसं न तथाधिवासं, वृद्धः प्रयाति पवनेन यदा जडत्वं, भोगैर्धनेन च तदा वद किं करोति? नार्थं शृणोति न पुनः स्थितिमीहते वा, एतत् कदा इत्युक्ते यदा सः वृद्धः भवति तदा न अर्थं शृणोति। अत्र अर्थं शृणोति इत्यस्य तात्पर्यम् अस्माभिः ऊहनीयं भवति। अर्थं शृणोति इत्युक्ते धनविषये सः न चिन्तयति इत्यर्थः स्वीकर्तुं शक्यते। अर्थः इति शब्दस्य तत्र धनम् इत्यपि अर्थः अस्ति। द्विधा वयम् अर्थशब्दस्य तात्पर्यं स्वीकर्तुं शक्नुमः। एकं तु अर्थयुक्तं वचनम् इति एकं, द्वितीयम् अर्थः इति शब्दस्य सम्पत् अथवा धनम् इत्येव। तमर्थं स्वीकुर्मः चेत् न अर्थं शृणोति इत्युक्ते तदा सः धनं न पश्यति अथवा धनविषये न चिन्तयति। न चिन्तयति इत्युक्ते चिन्तयितुं न शक्नोति। न पुनः स्थितिमीहते वा, सः स्थितिम् अपि न इच्छति। स्थितिः इत्युक्ते सः स्थातुं न इच्छति, इत्युक्ते जीवितः भवितुं न इच्छति। कदा एतत्? यदा सः वृद्धः भवति तदा। स्पर्शं न वेत्ति, तस्य स्पर्शज्ञानं नश्यति। न रसं, रसज्ञानं नश्यति। न तथा अधिवासम्, अधिवासः इति शब्दस्य गन्धः इति अर्थः अत्र। अस्मिन् प्रसङ्गे गन्धः इत्यर्थे प्रयुक्तम्। अधिवासः इति। अधिवासम् अपि सः न वेत्ति इत्युक्ते गन्धमपि सः ज्ञातुं न शक्नोति। इत्युक्ते तस्य स्पर्शज्ञानं नष्टं, रसज्ञानं न भवति, गन्धज्ञानमपि न भवति। एवम् एतादृशीं स्थितिम् आपन्नः सः वृद्धः प्रयाति पवनेन यदा जडत्वं। सः पवनेन यदा जडत्वं प्रयाति। पवनेन जडत्वं प्रयाति इति एतद् कश्चन विशेषप्रयोगः। पवनः इत्युक्ते वायुः, वायुना जडत्वं गच्छति इत्युक्ते मृतः भवति इति अर्थः। इत्युक्ते वायोः निर्गमनेन, प्राणस्य निर्गमनेन सः जडः भवति। अतः पवनेन जडः भवति, वायुना जडः भवति इत्युक्ते वायोः निर्गमनकारणेन सः जडः भवति इत्युक्ते मृतः भवति इति। तदा भोगैः धनेन च तदा वद किं करोति। तावत्पर्यन्तं तेन यत् अनुभूतम् अथवा तावत्पर्यन्तं तेन यत् अर्जितं तेन सः किं करोति? किमपि कर्तुं न शक्नोति इति। अनन्तरं रोगार्दितः स्पृशति नैव दृशापि भोज्यं तीव्रव्यथः स्पृहयते मरणाय जन्तुः। सर्वौषधेषु विफलेषु यदा विरौति धान्ये धने तदा वद किं करोति। प्रतिमा भगिनी, भवत्याः अन्म्यूट् अस्ति। प्रतिमा भगिनी,
मम ध्वनिः श्रूयते वा इदानीम्? इदानीं श्रूयते आं महोदय, श्रूयते श्रूयते महोदय। श्रूयते अस्तु। रोगार्दितः स्पृशति नैव दृशापि भोज्यं तीव्रव्यथः स्पृहयते मरणाय जन्तुः सर्वौषधेषु विफलेषु यदा विरौति धान्यैर्धनेन च तदा वद किं करोति। इदानीं पुनः रोगार्दितः इत्युक्ते रोगेण अर्दितः, अर्दितः इत्युक्ते पीडितः इत्यर्थः। स्पृशति नैव दृशापि भोज्यं, भोज्यं यत् वस्तु अस्ति इत्युक्ते भोक्तव्यम् अथवा भक्षणीयं वस्तु यदस्ति तत् दृशापि न स्पृशति। दृशापि न स्पृशति इत्युक्ते न खादति, न खादत्येव, खादितुं नैव शक्नोति, किन्तु सः न पश्यत्यपि, द्रष्टुमपि सः न शक्नोति। तीव्रव्यथः स्पृहयते मरणाय जन्तुः, तीव्रव्यथः सः मरणाय स्पृहयते इत्युक्ते मरणं प्राप्तुम् इच्छति। सर्वौषधेषु विफलेषु यदा विरौति, सर्वाणि औषधानि विफलानि इत्युक्ते केनापि औषधेन सः स्वस्थः न भवति अथवा सः इतः परं जीवितुं न शक्नोति इति एवं कारणेन यदा सः विरौति, विरौति इत्युक्ते विलापं यदा करोति, तदा धान्यैः धनेन च तदा वद किं करोति। धान्यैः वा धनेन वा इत्युक्ते धान्यैः इत्युक्ते यत्किमपि भोज्यमस्ति तादृशैः भोज्यवस्तुभिः अथवा धनेन सः किं करोति, किं कर्तुं शक्नोति। किमपि कर्तुं न शक्नोति इति तात्पर्यम्। अत्र वद किं करोति इत्युक्ते किमपि कर्तुं न शक्नोति इति अत्र सर्वत्रापि तात्पर्यम्। रोगार्दितः स्पृशति नैव दृशापि भोज्यं तीव्रव्यथः स्पृहयते मरणाय जन्तुः सर्वौषधेषु विफलेषु यदा विरौति धान्यैर्धनेन च तदा वद किं करोति। अनन्तरं निद्राच्छेद सखेद बान्धवजनः स्वोद्वेग वैद्योज्झितः पाकक्वाथ कदर्थितः परिजनैस्तन्द्रीभयात् क्षोभितः भग्नस्वास्थ्यमनोरथः प्रियतमावष्टब्धपादद्वयः पर्यन्ते वपुषः करोति पुरुषः किं शल्यतुल्यैर्धनैः। निद्राच्छेद सखेद बान्धवजनः, इदानीं तस्य स्थितिः कीदृशी भवति इति अत्र उच्यते। निद्रायाः छेदः भवति इत्युक्ते सः निद्रां न करोति, तेन कारणेन सखेदाः ये बान्धवजनाः इत्युक्ते तेन पीड्यमानाः अन्ये ये सन्ति इत्युक्ते तेन अन्येपि पीडिताः भवन्ति इत्युक्ते एषः स्वयं निद्रां न प्राप्नोति, एतेन अन्येपि पीडिताः भवन्ति। पुनः सोद्वेग वैद्योज्झितः, उद्वेगः इति शब्दस्य तत्र भयम् इत्यपि अर्थः अस्ति। पुनः अत्र तु किमपि औषधेन किमपि प्रयोजनं नास्ति इत्येवं एतया धिया अथवा एवं चिन्तनेन वैद्येन अपि सः उज्झितः इत्युक्ते त्यक्तः, इत्युक्ते वैद्योपि औषधदानं त्यक्तवान्, वैद्योपि चिकित्साम् इदानीं न करोति। पुनः पाकक्वाथ कदर्थितः, पाकक्वाथः इत्युक्ते क्वाथः इति शब्दस्य तत्र आयुर्वेदे कषायादिकं भवति खलु, इत्युक्ते रुग्णानां कृते कषायादिकं यद्भवति तदेव। तेन कदर्थितः, तेन कदर्थितः इत्युक्ते तस्य पानेन कृशः अथवा दुर्बलः सञ्जातः। परिजनैः तन्द्रीभयात् क्षोभितः, तन्द्रीभयात्, तन्द्रा इति शब्दस्य वस्तुतः निद्रा इत्यर्थः। अत्र अस्मिन् सन्दर्भे तन्द्रीभयात् इति एतस्य शब्दस्य तात्पर्यं किम् इति अत्र चिन्तनीयम्। परिजनैः क्षोभितः, परिजनाः इत्युक्ते तत्र तं परितः विद्यमानाः जनाः, तैः एषः क्षोभितः इति एवम् अर्थः एतेन शब्देन प्राप्यते।
क्षोभिताः वस्तुतः अत्र परिजनाः भवन्ति अस्मिन् सन्दर्भे, किन्तु अत्र एतस्य शब्दस्य समासं पश्यामः चेत् एषः परिजनैः क्षोभितः इत्यर्थः प्राप्यते। एतस्य तात्पर्यं चिन्तनीयम्। भग्नस्वास्थ्यमनोरथः, स्वास्थ्यं तथैव मनोरथः इत्येतद्वयमपि भग्नं। भग्नम् इत्युक्ते नष्टम्। प्रियतमावष्टब्धपादद्वयः, तत्र अत्रापि एतस्य तात्पर्यं चिन्तनीयम्। अवष्टम्भः इति शब्दस्य तत्र स्टिफ् भवति इत्यर्थः। अवष्टम्भः, स्तब्धः इति शब्दः पूर्वमपि आगतः खलु, स्तब्धग्रीवः इत्येवं। स्तब्धः इति शब्दस्य स्टिफ् इति अर्थः भवति, किन्तु अवष्टब्धः इति शब्दस्यापि अर्थः स एव। अवष्टम्भः इत्युक्ते स्टिफ्नेस् इति, अवष्टब्धः इत्युक्ते स्टिफ् इति। पादः तथा सञ्जातः इत्युक्ते तत्र पादं चालयितुं न शक्नोति इत्यपि तात्पर्यम् अत्र स्वीकर्तुं शक्नुमः। तत्र एतत् पार्श्ववायुः इति, पेरालिसिस् इति वदन्ति खलु, तेन यथा पादः न चलति तादृशीं स्थितिम् आपन्नः इति। किन्तु प्रियतमशब्दः अपि तत्र प्रयुक्तः। प्रियतमः इति पादद्वयस्य विशेषणमपि कदाचित् भवितुमर्हति अत्र। इत्युक्ते सर्वैः प्रकारैः सः दुर्बलः सञ्जातः, असमर्थः सञ्जातः इति तात्पर्यं एतेन प्राप्यते। पर्यन्ते वपुषः करोति पुरुषः किं शल्यतुल्यैः धनैः। पर्यन्ते इत्युक्ते अन्तिमकाले। पर्यन्तः इत्युक्ते अन्तिमकालः इत्यपि अर्थः भवति, अन्तिमस्थलम् इत्यपि अर्थः भवति। इत्युक्ते इदानीं मम गृहस्य अथवा मम भूमेः पर्यन्तभागः इत्युक्ते भूमेः सीमा प्रदेशः इत्यर्थः। इत्युक्ते अन्तिमः भागः। अतः पर्यन्तः इति शब्दस्य अन्तिमः प्रदेशः इत्यपि भवितुमर्हति, अन्तिमः कालः इत्यपि भवितुमर्हति। अत्र अन्तिमे काले इत्यर्थः। पर्यन्ते पुरुषः वपुषः किं करोति? शल्यतुल्यैः धनैः। इदानीं शल्यम् इत्युक्ते सूची। सूचीतुल्यम् अस्ति धनम् इत्युक्ते अस्मान् तुदति। तादृशेन धनेन सः वपुषः किं करोति? शरीरस्य किं करोति इत्युक्ते शरीरस्य किमपि कर्तुं न शक्नोति। एवञ्च निद्राच्छेदसखेदबान्धवजनः सोद्वेगवैद्योज्झितः पाकक्वाथकदर्थितः परिजनैस्तन्द्रीभयात् क्षोभितः भग्नस्वास्थ्यमनोरथः प्रियतमावष्टब्धपादद्वयः पर्यन्ते वपुषः करोति पुरुषः किं शल्यतुल्यैर्धनैः। अनन्तरम् अलङ्कृतः काञ्चनकोटिमूल्यैः महार्हरत्नैर्गजवाजिवाहैः निमेषमात्रं लभते न जीवं कालेन काले शिखया गृहीतः। काञ्चनकोटिमूल्यैः महार्हरत्नैः गजवाजिवाहैः अलङ्कृतः। गजवाजिवाहैः, गजः इत्युक्ते जानन्ति, वाजी इत्युक्ते अश्वः इत्यर्थः। वाहः इति शब्दस्य ये वहन्ति ते वाहाः इत्युक्ते अत्र गजाः अश्वाः च एव वाहाः इत्युक्ते वाहकाः, वाहनानि। एवञ्च गजादिभिः अश्वादिभिः वाहैः कीदृशैः? काञ्चनकोटिमूल्यैः। काञ्चनकोटिमूल्यैः इत्युक्ते कोटिसुवर्णमूल्यैः, कोटिसुवर्णानां यत् मूल्यं तादृशैः
तस्य मूल्येन युक्तैः गजैः अथवा अश्वैः अलङ्कृतः निमेषमात्रं लभते न जीवम् एकनिमेषमपि अधिककालं यावत् सः जीवं न लभते, प्राणं न लभते। इत्युक्ते यदा तस्य अन्तिमकालः सन्निहितः ततः परं सः एकनिमेषमप्यधिकं जीवितुं न शक्नोति। कालेन काले शिखया गृहीतः। काले काले इत्युक्ते अन्तिमकाले मरणकाले कालेन शिखया गृहीतः। कालः तं शिखायां गृह्णाति। अत्र शिखया गृहीतः इति तृतीयान्तः प्रयोगः कृतः। सामान्यतः शिखायां गृह्णाति, कालः तं शिखायां गृह्णाति, कालेन सः शिखायां गृहीतः इत्येवं तत्र प्रयोगः भवति। भवतु नाम। अनन्तरं निश्चेतनः काष्ठसमानकायः त्यक्तः क्षणात् पुत्रकलत्रमित्रैः शुभाशुभप्राक्तनकर्मभागी यत्राप्तरत्नैर्वद किं करोति। इदानीं निश्चेतनः इत्युक्ते चेतनारहितः इत्युक्ते मृतः, निर्जीवः। काष्ठसमानकायः, इदानीं तस्य शरीरं काष्ठेन समम् इत्युक्ते न स्पन्दते, तत्र कापि चेष्टा न भवति, काष्ठमिव तस्य शरीरं निश्चलं जातम्। त्यक्तः क्षणात् पुत्रकलत्रमित्रैः, सः पुत्रैः त्यक्तः, पुनः कलत्रैः, कलत्रम् इत्युक्ते पत्नीति। कलत्रम् इत्यद्यपि नपुंसकलिङ्गे अस्ति, तथापि पत्नी इत्यर्थः। तथैव मित्रैः, सः पुत्रैः त्यक्तः इत्युक्ते तस्य पुत्राः तं त्यक्तवन्तः, तस्य मित्राणि त्यक्तवन्ति, तस्य कलत्राणि अपि तं त्यक्तवन्ति। तत्र नपुंसकलिङ्गे वक्तव्यम्। इदानीं शुभाशुभप्राक्तनकर्मभागी, प्राक्तनानि यानि कर्माणि शुभानि वा अशुभानि वा तेषां कर्मणां फलं सः भजते इत्युक्ते प्राप्नोति। शुभानां कर्मणाम् अथवा अशुभानां कर्मणां फलानि सः भजते, प्राप्नोति। अतः शुभाशुभप्राक्तनकर्मभागी सः यत्नाप्तरत्नैः वद किं करोति। यत्नेन आप्तैः रत्नैः, सः प्रयत्नेन यानि रत्नानि आप्तवान् इत्युक्ते यत् धनम् आप्तवान्, यं निधिं पूर्वम् आप्तवान्, सम्पादितवान्, तेन सः किं करोति, पुनः किमपि कर्तुं न शक्नोति इति तात्पर्यम्। निश्चेतनः काष्ठसमानकायः त्यक्तः क्षणात् पुत्रकलत्रमित्रैः शुभाशुभप्राक्तनकर्मभागी यत्नाप्तरत्नैः वद किं करोति। अनन्तरं तस्मात् प्रभूत विभवोद्भव विभ्रमेण भूताभिभूत इव मा भव साभिमानः एताः श्रियः प्रबललोभधनान् घनान्धकार विद्युल्लता परिचिताः सहसैव यान्ति। एतद् धनं कीदृशं भवति इत्युक्ते विद्युल्लता इव, प्रबललोभघनान्धकार विद्युल्लता परिचिताः। अत्र लोभरूपः यः घनान्धकारः, तस्मिन् घनान्धकारे विद्युल्लता इव, तत्र विद्युत् कथं भवति इत्युक्ते तत्र महान् अन्धकारः भवति, तत्र विद्युत् केवलं क्षणमात्रं भवति। यदा विद्युत् भवति तदानीं तत्र अन्धकारे परितः विद्यमानानि वस्तूनि दृश्यन्ते, किन्तु केवलं क्षणमात्रं, ततः परं पुनः अन्धकारः एव आच्छादितः भवति। अतः लोभरूपे अन्धकारे एतद् धनं कीदृशम् इत्युक्ते विद्युल्लता इव, इत्युक्ते लोभिनः केवलं क्षणिकं समाधानं ददाति, क्षणिकीं तृप्तिं ददाति। अतः वदति तस्मात् प्रभूत विभवोद्भव विभ्रमेण भूताभिभूत इव मा भव साभिमानः।
अत्र भकारः पुनः पुनः आवर्तते। तस्मात् तेन कारणेन प्रभूत विभवोद्भव विभ्रमेण प्रभूताः ये विभवाः, विभवाः इत्युक्ते धनानि अथवा ऐश्वर्याणि सम्पदः, तस्य उद्भवः इत्युक्ते तस्य उत्पत्तिः। तेन जातः यः विभ्रमः, विभ्रमः इत्युक्ते अहङ्कारः, तेन अथवा विभ्रमः इत्युक्ते अतीव सन्तोषः, अतीव आनन्दः, तेन भूताभिभूतः इव साभिमानः मा भव। साभिमानः इत्युक्ते अहङ्कारी इत्यर्थः। अभिमानः इत्युक्ते अहङ्कारः, साभिमानः इत्युक्ते अभिमानेन सहितः इत्युक्ते अहङ्कारी इत्यर्थः। अहङ्कारी मा भवतु। कथं? भूताभिभूतः इव, भूतेन अभिभूतः इव इत्युक्ते भूतेन गृहीतः इव। अतः एताः श्रियः इत्युक्ते एताः सम्पदः प्रबललोभघनान्धकार विद्युल्लता परिचिताः इत्युक्ते अतीव क्षणिकाः, सहसैव यान्ति। पुनः अत्र सहसा इति शब्दः आगतः। सहसा इत्युक्ते झटिति, झटित्येव यान्ति, गच्छन्ति, अपगच्छन्ति इति। अनन्तरं नष्टे लज्जितवित्तनार्थविभवे साम्राज्यभोगे पुरा श्रूयन्ते नलरामपाण्डुतनयाः कष्टं प्रविष्टा वनं। शक्रः श्रीविरहे विवेश नलिनी नालान्तरालं ह्रिया कस्यास्था विधि विविधावधान विधिना निस्सन्निधाने धने। निस्सन्निधानं धनम्। अत्र सन्निधानम् इति शब्दस्य एकत्र स्थितिः इत्यर्थः। निस्सन्निधानम् इत्युक्ते यत् एकत्र न तिष्ठति तत् इत्युक्ते निर्गतं सन्निधानं यस्मात् तत् इति एवं विग्रहवाक्यं वक्तव्यम्। इत्युक्ते यस्य सन्निधानमेव न भवति, यस्य एकत्र स्थिररूपेण स्थितिः न भवति, तादृशमस्ति निस्सन्निधानं। किं तत्? धनम्। तेन कस्य आस्था, तादृशे धने कस्य आस्था भवति, कस्य विश्वासः भवितुमर्हति। किमर्थं? इदानीं पूर्वम् इतिहासे प्रवृत्तानि कानिचन दृष्टान्तानि सः दर्शयति। पूर्वं नष्टे लज्जितवित्तनाथ विभवे साम्राज्यभोगे पुरा। पुरा इत्युक्ते पूर्वं, पूर्वस्मिन् काले किं जातं? केषाञ्चित् साम्राज्यभोगः नष्टः। इत्युक्ते राज्यभोगः, साम्राज्यस्य सुखं नष्टं। केषाम् इति अग्रे वदति। पुनः लज्जितवित्तनाथ विभवे। तत्र वित्तनाथः इति सामान्यतः कुबेरमुद्दिश्य प्रयुज्यते, अथवा अत्र वित्तनाथः इति राजानमुद्दिश्यापि कदाचित् वक्तुं शक्यते। लज्जिताः ये वित्तनाथाः तेषां विभवः इत्येवं तत्र तात्पर्यं गृहीतव्यं भवति। इत्युक्ते वित्तनाथानां राज्ञां विभवः नष्टः। तत्र लज्जितशब्दः अपि योजितः, तस्य औचित्यं किम् इति चिन्तनीयम्। इत्युक्ते यत् केषाञ्चित् राज्ञां विषये उच्यते। के ते इत्युक्ते नल राम पाण्डुतनयाः। नलः तथैव रामः तथैव पाण्डुतनयाः इत्युक्ते पाण्डवाः। तेषां राजभोगः नष्टः, साम्राज्यभोगः नष्टः। तेन किं जातं? ते कष्टं वनं प्रविष्टाः। कष्टम् इत्युक्ते अतीव
कष्टेन युक्तम् इत्यर्थः अत्र कष्टम् इति शब्दस्य कष्टशब्दः कदाचित् विशेष्यनिघ्नरूपेणापि प्रयुज्यते इत्युक्ते विशेषणरूपेण कष्टं वनम् इति वने कष्टं वस्तुतः भवति किन्तु वनमेव कष्टम् इत्युक्ते वनमेव कष्टेन युक्तम् इत्यर्थे अत्र एवञ्च कष्टं प्रविष्टा वनम् एवञ्च नलः सः द्यूते सर्वमपि परित्यज्य वनं गतः रामः सः तु पितुः आदेशानुगुणं वनं गतः पाण्डुतनयाः ते तु तेषामपि तत्र द्यूते पराजयः जातः इति कारणेन तेपि वनं गताः इति एतेषां कथा श्रूयते पुनः शक्रः श्रीविरहे विवेश नलिनी नालान्तरालं ह्रिया शक्रः शक्रः इत्युक्ते इन्द्रः श्रीविरहे सम्पदः विरहे सति इत्युक्ते अस्ति खलु पौराणिकी कथा तत्र देवानां सर्वाः अपि सम्पदः नष्टाः तेन अतः एव समुद्रमथनं कृतवन्तः इत्येवं पौराणिकी कथा या अस्ति तदाधारेण उच्यते यदा सर्वाः सम्पदः नष्टाः देवानां तदा शक्रः इन्द्रः किं कृतवान् नलिनी नालान्तरालं प्रविष्टवान् नलिनी इत्युक्ते कमलं कमलस्य नाले प्रविष्टवान् कमलस्य नालं प्रविश्य तस्य अन्तः आत्मानं गोपितवान् किमर्थं ह्रिया ह्रीः इत्युक्ते लज्जा इत्यर्थः ह्रिया इत्युक्ते लज्जया एषा तु पौराणिकी काचित् कथा तत्र सम्पदः यदा नष्टाः तदा तत्र इन्द्रः लज्जया नलिनी नालस्य इत्युक्ते कमलनालस्य अन्तः आत्मनं गोपितवान् इति एवं एतेन कारणेन एतेषामपि स्थिररूपेण कदापि सम्पत् नासीत् तर्हि एतादृशे धने कस्य आस्था भवति विविधावधानविधिना निस्सन्निधाने इत्युक्ते विविधानि अवधानानि कृतानि चेदपि इत्युक्ते तस्य रक्षणोपायाः अनेके रक्षणोपायाः कृताः चेदपि तत् दीर्घकालं यावत् न तिष्ठति तादृशे धने कस्य आस्था भवति कस्य विश्वासः भवति इत्युक्ते कस्यापि आस्था न भवति कस्यापि विश्वासः तत्र न भवति इति अनन्तरम् इत्युक्तोऽप्यसकृत् पत्न्या स्वलोभात् न चचाल सः स्वभावः सर्वभूतानां सहजः केन वार्यते इदानीं यतस्य नन्दः इति खलु तस्य नाम कृपणः तस्य तम् उद्दिश्य तस्य पत्नी एतानि वचनानि उक्तवती एतावत्पर्यन्तम् इदानीम् एतावत्पर्यन्तम् उक्तानि वचनानि कानि इति चेत् तं कृपणम् उद्दिश्य तस्य पत्न्या कृताः एते उपदेशाः किन्तु एतान् उपदेशान् श्रुत्वा अपि सः असकृत् पत्न्या उक्तः अपि एतत् सा एकवारम् उक्तवती इति न अनेकवारम् उक्तवती तथापि सः स्वलोभात् न चचाल स्वस्य लोभात् इत्युक्ते धनविषये तस्य यः लोभः आसीत् तस्मात् लोभात् न चचाल इत्युक्ते विचलितः न जातः चलति इत्यस्य लिट्लकारः चचाल इति इत्युक्ते सः विचलितः न जातः इत्युक्ते तस्य लोभः किञ्चिदपि न्यूनः न सञ्जातः तदेव तत्र वदति स्वभावः सर्वभूतानां सहजः केन वार्यते सर्वेषामपि भूतानां सहजः स्वभावः इदानीम् एतस्य सहजः स्वभावः कः इति चेत् लोभः एव कृपणता एव सः केन वार्यते केन निवारयितुं शक्यते जन्मजातः स्वभावः अतः केनापि वारयितुं न शक्यते इति
इत्युक्तो व्यसकृत्पत्न्या स्वलोभान्न चचालसः स्वलोभान्न चचालसः स्वभावः सर्वभूतानां सहजः केन वार्यते। ततः स काले लोभेन भिषग्भैषज्यवर्जितः कोशे निधानकुम्भेषु लीनपृष्ठो व्यपद्यत। अत्र व्यपद्यत इत्युक्ते मरणं प्राप्तवान् इत्यर्थः। ततः सः काले, काले इत्युक्ते एवं काले अतीते सति लोभेन भिषग्भैषज्यवर्जितः, भिषक् इत्युक्ते वैद्यः, भैषज्यम् इत्युक्ते चिकित्सा इत्यपि अर्थः अस्ति, औषधम् इत्यपि अर्थः अस्ति। इत्युक्ते वैद्यस्य चिकित्सया वर्जितः इत्युक्ते लोभकारणेन सः चिकित्सामपि न प्राप्तवान्, वैद्यानां चिकित्सामपि सः न प्राप्तवान् इत्यर्थः। सः वैद्यसमीपं न गतवान्, चिकित्सां न प्राप्तवान्, केन कारणेन? लोभेन। तेन तस्य का स्थितिः सञ्जाता इत्युक्ते कोशे निधानकुम्भेषु लीनपृष्ठः व्यपद्यत। निधानकुम्भेषु लीनपृष्ठः इति, तत्र निधीनां कुम्भाः ये सन्ति इत्युक्ते यत्र तेन निधयः स्थापिताः, धनं तेन यत्र येषु कुम्भेषु स्थापितं तस्मिन् कुम्भे लीनपृष्ठः इत्युक्ते तस्यैव सोऽपि निमग्नः सञ्जातः इति। लीनपृष्ठः इत्युक्ते तत्रैव सोऽपि लीनः। व्यपद्यत मरणं प्राप्तवान्। ततः स काले लोभेन भिषग्भैषज्यवर्जितः कोशे निधानकुम्भेषु लीनपृष्ठः व्यपद्यत। अदत्तभुक्तमुत्सृज्य धनं सुचिररक्षितं मूषका इव गच्छन्ति कदर्याः स्वक्षये क्षयम्। सुचिररक्षितं धनम् उत्सृज्य, सुचिरं रक्षितम् इत्युक्ते दीर्घकालं यावत् तेन रक्षितमासीत् तद्धनं, तत् धनम् उत्सृज्य इत्युक्ते त्यक्त्वा, उत्सृज्य इत्युक्ते त्यक्त्वा, पुनः तद्धनं कीदृशम्? अदत्तभुक्तं, न दत्तं न भुक्तं च। तत्र अ इति यत् आरम्भे उक्तम् इत्युक्ते नकारः यः अत्र उक्तः सः उभयत्रापि अन्वेति। अदत्तं तथैव अभुक्तम्। एवञ्च अदत्तभुक्तं यत् धनमस्ति किन्तु सुचिरं रक्षितं, तस्य मरणपर्यन्तमपि रक्षितं यत् धनं, तत्सर्वम् उत्सृज्य, तत्सर्वं त्यक्त्वा कदर्याः स्वक्षये, मूषकाः इव क्षयं गच्छन्ति। अत्र स्वक्षये इत्युक्ते स्वगृहे इत्यर्थः। क्षयः इति शब्दस्य क्षयम् इति शब्दस्य गृहम् इत्यपि अर्थः अस्ति। क्षयम् इति शब्दस्य क्षेत्रम् इत्यपि अर्थः अस्ति, क्षयम् इति शब्दस्य गृहम् इत्यपि अर्थः अस्ति। पुनः क्षयम् इति शब्दस्य नाशः इत्यपि अर्थः अस्ति। सः अर्थः वस्तुतः प्रसिद्धः, किन्तु सः क्षये कृषिं करोति इत्युक्ते सः क्षेत्रे तस्य कृषिभूमिः या अस्ति तस्यां भूमौ अथवा तस्मिन् कृषिक्षेत्रे सः कृषिं करोति इत्यर्थः। सः क्षये कृषिं करोति इत्युक्ते क्षयशब्दस्य सोऽपि अर्थः अस्ति। अद्य विरामः, सः क्षये एव अस्ति इत्युक्ते सः गृहे अस्ति इति। एतस्मिन् अर्थे सामान्यतः प्रयोगः न क्रियते, किन्तु विरलप्रयोगः तथापि श्रूयते। अतः स्वक्षये इत्युक्ते स्वगृहे क्षयं गच्छन्ति, नाशं गच्छन्ति इत्युक्ते नष्टाः भवन्ति। के? कदर्याः, मूषकाः एव। यथा मूषकाः क्षयं यान्ति, स्वगृहे एव क्षयं यान्ति, क्षयं गच्छन्ति इत्युक्ते नष्टाः भवन्ति, तद्वदेव
कदरीयाणामपि सा एव स्थितिः इति। तस्य यातस्य निरयं निनाय नृपतिर्धनं पर्यन्ते राजगामिन्यः लुब्धानां धनसम्पदः। तस्य यातस्य निरयं यातस्य तस्य। निरयः इति शब्दस्य दुःखम् इत्यपि अर्थः अस्ति, नरकम् इत्यपि अर्थः अस्ति। अतः अत्र उभयथापि स्वीकर्तुं शक्यते। नरकं गतस्य तस्य नृपतिः धनं निनाय, तस्य धनं नृपतिः राजा नीतवान्। राजा किमर्थं नीतवान् इत्यस्य कारणं किमपि अत्र नोक्तं। कररूपेण स्वीकृतवान् इति वा अथवा तेन तत्र कारणं किमिति अत्र किमपि नोक्तं, किन्तु अन्ततो गत्वा तत् राजाधीनं जातं, राजा तद् धनं नीतवान्। अतः पर्यन्ते राजगामिन्यः लुब्धानां धनसम्पदः। एतेन कारणेन लुब्धानाम् इत्युक्ते लोभिनां धनसम्पदः पर्यन्ते राजगामिन्यः भवन्ति। इत्युक्ते अन्ततो गत्वा राजानं गच्छन्ति, इत्युक्ते तेषां धनं राज्ञाम् अधीनं भवति इति। अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु। अग्रिमभागं वयम् अग्रिमकक्षायां पठामः। महोदय, भवान् तत्र शिखायां गृहीतः इति तत्र प्रयोगे भवान् शिखां गृहीतः, शिखया गृहीतः, तत्र भवान् उक्तवान् किल शिखाया सप्तमी भवितव्यम् इति। परन्तु तत्र त प्रत्ययः अस्ति किल। यदि अहम् एतादृशवाक्यं निर्माणं वदामि, तया गृहीतः स्यूतः एषः, वाक्यं शुद्धं खलु? शुद्धमेव। That means this is a bag that was held by her. Kila तथा एव अहं वक्तुं शक्नोमि किल। This the shikha was held by whoever that karta is इति। न तत्तु तथा वक्तुं शक्यते। इदानीं सामान्यतः इदानीम् उदाहरणार्थं कश्चित् धावति, चोरः कश्चित् धावति, आरक्षकः चोरं गृहीतवान्, आरक्षकेण चोरः गृहीतः, तत्र चोरः कर्म, अतः चोरः इति तत्र कर्मणि प्रयोगः खलु। अतः कर्मणि प्रयोगे चोरः इति प्रथमान्तम्, अथवा यदि कर्तरिप्रयोगं कुर्मः अत्र कर्तरिप्रयोगः अस्ति वा? अस्तु अस्तु, अत्र कर्तरिप्रयोगः अस्ति वा? अस्तु अस्तु, अत्र कर्मणि प्रयोगः एव, किन्तु अहं तत्र वदामि प्रयोगभेदः कथं भवति इति केवलं वदन् अस्मि। इदानीम् आरक्षकः चोरं गृहीतवान्, प्रयोगे चोरः एव तत्र कर्म, किन्तु इदानीम् एवमपि प्रयोगः भवति, आरक्षकः चोरं कण्ठे गृहीतवान्, अथवा आरक्षकः चोरं हस्ते गृहीतवान्। इदानीं चोरं गृहीतवान्, चोरः तत्र कर्म। इदानीं चोरं यदा गृह्णाति तदानीं चोरस्य कमपि एकम् अवयवं खलु गृह्णाति, इत्युक्ते कण्ठं वा हस्तं वा कथमपि, तस्य शिखां वा तस्य केशं वा कथमपि गृह्णाति। तदा सः अवयवः अधिकरणं भवति, इत्युक्ते तत्र सप्तमी विभक्तेः प्रयोगः क्रियते, एवं सामान्यनियमः। अतः इदानीं गां शृङ्गे गृह्णाति, अथवा इदानीं चोरं धावन्तं चोरं केशे गृह्णाति इति। धावतः चोरस्य केशं गृह्णाति इति प्रयोगः कर्तुं शक्यते। यदि केशाः एव तत्र कर्मरूपेण भवन्ति तर्हि केशं गृह्णाति, अथवा हस्तं, चोरस्य हस्तं गृह्णाति इति वक्तुं शक्यते। किन्तु चोरः कर्म चेत् तर्हि चोरस्य अवयवः तत्र अधिकरणं भवति। अतः चोरं हस्ते गृह्णाति, चोरं कण्ठे गृह्णाति, चोरं केशे गृह्णाति इत्येवं प्रयोगः। तथा प्रयोगं पश्यामः चेत् अत्र
किं भवेत् कालेन सः गृहीतः कः सः कदरीयः सः पुरुषः इति इदानीं पुरुषः इति शब्दं स्वीकुर्मः पुरुषः कालेन गृहीतः तर्हि पुरुषः तत्र कर्म किन्तु सः पुरुषः कस्मिन् गृहीतः इत्युक्ते शिखायां गृहीतः इति वस्तुतः प्रचुरप्रयोगः एषः भवति तत्र शिष्टप्रयोगानुगुणम् अन्यत्र सर्वत्र वयं यादृशं प्रयोगं पश्यामः तदनुगुणम् अत्र शिखया इति स्थाने शिखायाम् इति भवेत् किन्तु अत्र तृतीयान्तप्रयोगः कृतः तावदेव अवगतम् अवगतं धन्यवादः महोदय महोदय केशे गृहीतवान् इति वक्तव्यं वा अथवा केशेषु इति तत्र केशशब्दः एकवचनं वा बहुवचनं वा तत्र उभयतापि शक्यते चिन्ता नास्ति शक्यते अस्तु महोदय एकः प्रश्नः तत्र मा भव साभिमानः इति अस्ति यत्र मा इति भवति तत्र कदाचित् लुङ्लकारः अपि आगच्छति खलु यथा मा भूः सत्यं भेदः कः सत्यं सत्यं कदाचित् लुङ्लकारो अपि भवति किन्तु लुङ्लकारः एव भवेदिति नियमः नास्ति लुङ्लकारः भवति चेत् तत्र अकारस्य लोपः भवति इत्येवं नियमः किन्तु लोट्लकारस्यापि प्रयोगः कर्तुं शक्यते मा इत्यनेन सह मा गच्छतु मा पश्यतु इत्येवं लोट्लकारस्य प्रयोगः निश्चयेन कर्तुं शक्यते कदाचित् लोट्लकारार्थे मा इत्यनेन सह लुङ्लकारस्य अपि प्रयोगः भवति तावदेव अतः लुङ्लकारस्य एव प्रयोगः करणीयः इति नास्ति नियमः वस्तुतः प्रसिद्धप्रयोगः लोट्लकारस्य एव तत्र उपसर्गस्य योजनेन अपि लुङ्लकारः कर्तुं शक्नुमः वा यथा मा कार्षीः इति अस्ति तत्र मा स्वीकार्षीः अपि वक्तुं शुद्धम् एव वा स्व्यकार्षीः इति वा इत्युक्ते अकारस्य लोपं कृत्वा भवती वदन्ति अस्ति आमां सत्यं सत्यं तत्र तादृशप्रयोगः न स्मर्यते मया इदानीं कुत्रापि कृतं तादृशं प्रयोगं दृष्ट्वा एव अहं वक्तुं शक्नोमि इदानीं सम्प्रति स्मरामि तथा कोऽपि प्रयोगः कृतो वा इति मा भूः तत्र मा अनुभूः इति वक्तुं शक्यते वा इति प्रश्नः आसीत् तत्र तदेव ज्ञातवान् तदेव तादृशः प्रयोगः मया न श्रुतः यतोहि अत्र तु उपसर्गेण सह योजयितुं शक्यते वा न वा इति विषये पृथक् कोऽपि नियमः नोक्तः तत्र नियमः केवलम् एतावानेव अस्ति मा इत्यस्य प्रयोगे यदि लुङ्लकारस्य प्रयोगः क्रियते तर्हि अकारस्य लोपः करणीयः इति तत्र उपसर्गसहितम् अथवा उपसर्गरहितम् एव भवेदिति तद्विषये विशेषनियमः कोऽपि नोक्तः अतः तत्र शिष्टप्रयोगं दृष्ट्वा एव अस्माभिः वक्तव्यं भवति किमपि तादृशं लब्धं चेत् अहं वदिष्यामि अस्तु महोदय धन्यवादः सम्प्रति किमपि वक्तुं न शक्नोमि किमपि तादृशं प्रयोगं यदि प्राप्नोमि तर्हि वदिष्यामि अन्यः कोऽपि प्रश्नः महोदय वदतु भगिनि ಅಂದ್ರೆ ಕ್ಷಯ ಅಂದ್ರೆ ನಾವು ಯಾವ ಇಷ್ಟುವರೆಗೆ ಕೇಳಿದ್ದಂದ್ರೆ ಕ್ಷಯ ಅಂದ್ರೆ ಕ್ಷೇತ್ರ ಅಂತ ಕೇಳಿದ್ದೆ ಇವತ್ತು ನಾನು ಅಂದ್ರೆ ಅದೇ ರೀತಿ ಎಲ್ಲ ತುಂಬಾ ಕಡೆ ಇದೆಯಾ ಪ್ರಯೋಗ ಆ ಪ್ರಯೋಗ ಆದ್ರೆ ಕ್ಷಯಕ್ಕೂ ಕ್ಷೇತ್ರ तत्र तादृशाः प्रयोगाः विरलाः अतीव विरलाः अधिकाः प्रयोगाः न सन्ति ಅಂದ್ರೆ ಆ ಅರ್ಥ ಇದೆ ಅದಕ್ಕೆ ಹಾಗಿದ್ರೆ ಕ್ಷಯ आम् सत्यं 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 ಆ ಅರ್ಥ ಇವತ್ತು ನಾನು ಕೇಳಿದೆ ಕ್ಷೇತ್ರ सः अर्थः अस्ति किन्तु तस्मिन् अर्थे प्रयोगः विरलः
अतः ಪ್ರಯೋಗ ಇಲ್ಲ. क्षयशब्दस्य प्रसिद्धः अर्थः नाशः इत्येव. ಹೌದು, ಕ್ಷಯ ಅಂದ್ರೆ ನಾಶ. ಅದೇ ಕ್ಷೇತ್ರ ಅಂತ ಹೇಳಿದ ತಕ್ಷಣ ಅದು ಬೇರೆ ವಾಕ್ಯದಲ್ಲಿ ಸೇರಿಸುವಾಗ ಆ ಅರ್ಥವೇ ನಮ್ಗೆ ಹೊಳೆಯುವುದೇ ಇಲ್ಲ ಸರಿಯಾಗಿ. ಸರಿ, ಅದು ಅಪರೂಪಕ್ಕೆ ಇದು ಆ ತರ ಒಂದು ಅರ್ಥ ಬರೋ ಹಾಗೆ ಉಪಯೋಗಿಸಿದ್ದಾರೆ ಅಂತೆ ಅಷ್ಟೇ. ಸತ್ಯಂ ಸತ್ಯಂ. ಸರಿ ಸರಿ ಸರಿ, ಧನ್ಯವಾದ. अन्यः कोऽपि प्रश्नः अस्ति वा? नास्ति चेत् शान्तिमन्त्रेण समापयितुं शक्नुमः. अस्तु, शान्तिमन्त्रं वदामि. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्तिः. शुभरात्रिः सर्वेभ्यः.